नमो भगवते वासुदेवाय। अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच। तस्यां विदर्भो जनयत्पुत्रौ नाम्ना कुशक्रथौ। तृतीयं रोमपादं च विदर्भकुलनन्दनम्। रोमपादसुतो बभ्रोः कृतिरजायत। कुसिकस्तस्सुतस्तस्माच् चेदिश्चैत्यादयो नृप। क्रथस्य कुन्तिः पुत्रोऽभूत् दृष्टिस्तस्याथ निर्वृतिः। ततो दशार्हो नाम्नाभूत् तस्य व्योमः सुतस्ततः। जीमूतो विकृतस्तस्य यस्य भीमरथः सुतः। ततो नवरथः पुत्रो जातो दशरथस्ततः। करम्भे शकुनेः पुत्रो देवरातस्तदात्मजः। देवछत्रस्ततस्तस्य मधुः कुरुवशादनुः। पुरुहोत्रस्त्वनुः पुत्रस्तस्यायुः सात्वतस्ततः। भजमानो भजिर्दिव्यो वृष्णिर्देवा वृधोऽन्धकः। सात्वतस्य सुताः सप्त महाभोजश्च मारिस। भजमानस्य निम्लोचिः किङ्किडो दृष्टिरेव च। एकस्यामात्मजाः पत्न्यामन्यस्यां च त्रयः सुताः। शताजिच्च सहस्राजि दैताजिदिति प्रभो। बभ्रुर्देवा वृधसुतस्तयोः श्लोकौ पठन्त्यमो। यथैव शृणुमो दूरात् सम्पश्यामस्तथान्तिकात्। बभ्रुः श्रेष्ठो मनुष्याणां देवैर्देवा वृथा समः। पुरुषाः पञ्चषष्टिश्च षट्सहस्राणि चाष्ट च। ये मृतत्वमनुप्राप्ता बभ्रुर्देवा वृथादपि। महाभोजोऽपि धर्मात्मा भोजा आसंस्तदन्वये। वृष्णेः सुमित्रः पुत्रो भूद्युधाजिच्च परन्तप। सिनस्तस्यानमित्रश्च निम्नो भूदनुमित्रतः। सत्राजितः प्रसेनश्च निम्नस्याप्यासतुः सुतौ। अनमित्रसुतो योऽन्यः सिनस्तस्याथ सत्यकः। युधानः सतिर्वै जयस्तस्य कुडिस्ततः। युगन्धरो न मित्रस्य वृष्णिः पुत्रो परस्ततः। स्वफल्कश्चित्ररथश्च गान्धिन्याञ्च सुफल्कतः। अक्रूरप्रमुखा आसन् पुत्रा द्वादश विश्रुताः। आसङ्गः सारमेयश्च मृतुरो मृदुविद्गिरिः। धर्मवृद्धा सुकर्मा च क्षेत्रोपेक्षोरिमर्दनः। शत्रुघ्नो गन्धमादश्च प्रतिबाहुश्च द्वादश। तेषां स्वसा सुचिराख्या द्वावक्रूरसुतावपि। देववानुपदेवश्च तथा चित्रिरथात्मजाः। पृथुर्विदुररथाद्याश्च बहवो वृष्णिनन्दनाः। कुकुरो भजमानश्च शुचिः कम्बलबर्हिषः। कुकुरस्य सुतो विलोमातनयस्ततः। कपोतिरोमा तस्यानुः सखा यस्य च तुम्बुरुः। अन्धको दुन्दुभिस्तस्मा दरिद्योतः पुनर्वसुः। तस्याः पश्चाहुकी च कन्या चैवाहुकात्मजौ। देविकश्चोग्रसेनश्च चत्वारो देवकात्मजाः। देववानुपदेवश्च सुदेवो देववर्धनः। तेषां स्वसारः सप्तासन् धृतदेवादयो नृप। शान्तिदेवोपदेवा च श्रीदेवा देवरक्षिता। सहदेवा देवकी च वसुदेव उवाहिताः। कंसः सुनामान्यग्रोधः कङ्कः शङ्कुसुहोस्तथा। राष्ट्रपालोऽथ षष्टिश्च तुष्टिमानौ कृसेनयः। कंसा कंसवती कङ्का सूर्यभूराष्ट्रपालिका। उग्रसेना दुहितरो वसुदेवानुजस्त्रियः। शूरो विदुरथा दासी भजमानः सुतस्ततः। शनिस्तस्मा स्वयं भोजो
हृदि कस्तत्सुतो मतः देवबाहु सतधनुः कृतवर्मेति तत्सुताः देवमीढस्य शूरस्य मारिसा नाम पत्न्यभूत् तस्यां स जनयामास दशपुत्रान् कल्मषान् वसुदेवं देवभागं देवश्रवसमानकं सञ्जयं शामिकं कङ्कं शमीकं वत्सकं रकं देवदुन्दुभयो नेदो रानकायस्य जन्मनि वसुदेवं हरेः स्थानं वदन्त्यानकदुन्दुभिं प्रथा च श्रुतदेवा च श्रुतकीर्तिः श्रुतश्रवाः राजाधिदेवी चैतेषां भगिन्यः पञ्चकन्यकाः कुन्तेः सख्यो पिता सूरो ह्यपुत्रस्य पृथामदात् सापि दुर्वससो विद्यां देवहूतिं प्रतोषितात् तस्या वीरपरीक्षार्थ माजुहाविरविंशुचिं तदैवोपागतं देवं वीक्ष्य विस्मितमानसा प्रत्ययार्थं प्रयुक्ता मे याहि देवक्षमस्व मे अमोघं दर्शनं देवि आदित्ये त्वयि चात्मजं योनिर्यथा न दुष्येत कर्ताहं ते सुमध्यमे इति तस्यां स आधाय गर्भं सूर्यो दिवं गतः सद्यः कुमारः सञ्जज्ञे द्वितीय इव भास्करः तं सात्यजन्यदीतो ये कृच्छ्राल्लोकस्य बिभ्यति प्रपितामहस्तामुवाह पाण्डुर्वै सत्यविक्रमः कृतदेवान्तुकारोऽसो वृद्धशर्मा समग्रहीत् यस्यामभूदन्तवक्त्र ऋषिशप्तोदितेः सुतः कैकेयो दृष्टकेतुश्च श्रुतकीर्तिमविन्दत सन्तर्दनादयस्तस्य पञ्चासन् कैकयाः सुताः राजाधिदेव्यामावन्त्यो जयसेनो जनिष्ठः दमघोषश्चेदिराजः श्रुतस्रव समग्रहीत् शिशुपालः सुतस्तस्याः कथितस्तस्य सम्भवः देवभागस्य कंसायां चित्रकेतुबृहत्वलौ कंसवत्यां देवस्रवसः सुवीर इषुमास्तथा कङ्कायामानिकाच्चातः सत्याजित्पुरुजित् तथा सञ्जयो राष्ट्रपाल्यां च व्रसदुर्मर्षणादिकान् हरिकेश हिरण्याक्षौ शूरभूम्यां च शामकः मिश्रकेश्यामप्सरसि ब्रकादीन् वत्सकस्तथा तक्षे पुष्करशालादीन् दुर्वाक्षामृग आदधे सुमित्रार्जुनपालादीन् क्षमीकात्तु सुदामिनी कङ्कश्च कर्णिकायां वै ऋतधाम जयावपि पौरवीरोहिणी भद्रा मदिरारोचनाइला देविकी प्रमुखा आसन् पत्ने आनकदुन्दुभेः बलं गदं सारणं च दुर्मदं विपुलं ध्रुवं वसुदेवस्तो रोहिण्यां क्रतादेनुदपादयत् सुभद्रो भद्रवाहश्च दुर्मदो भद्र एव च पौरव्यास्तनया हेते भूताद्या द्वादशाभवन् नन्दोपनन्दकृतक शूराद्या मदिरात्मजाः कौसल्या केशिनं त्वैक मसूतकुलनन्दनं रोचिनायामतो जाता हस्तहीमाङ्गदादयः इलायामुरुबल्कादीन् यदुमुख्या नजीजनत् विपृष्ठो धृतदेवाय मेक आनकदुन्दुभेः शान्तिदेवात्मजा राजन् श्रमप्रतिश्रुतादयः राजानः कल्पवर्षाद्या उपदेवासुता दश वसुहंस सुवंसाद्याः श्रीदेवायास्तु षट्सुताः देवरक्षितया लब्धा नवचात्र गदादयः वसुदेवः सुतानष्टा वादधे सह देवया पूर्वविश्रुतमुख्यास्तु साक्षाद्धर्मो वसूनिव वसुदेवस्तु देवक्या मष्टपुत्रानजीजनत् कीर्तिमन्तं सुसेनं च भद्रसेनमुदारधीः ऋजुं सम्मर्दनं भद्रं सङ्कर्षणमहीश्वरम् अष्टमस्तु तयोरासीत् स्वयमेव हरिः किल
सुभद्रा च महाभागा तव राजन् पितामही। यदा यदेह धर्मस्य क्षयो वृद्धिश्च पाप्मनः तदा तु भगवानेश आत्मानं सृजते हरिः। नाह्यस्य जन्मनो हेतुः कर्मणो वा महीपते। आत्ममायां विनेशस्य परस्य द्रष्टुरात्मनः यन्माया चेष्टितं पुंसः स्थित्युत्पत्त्यप्ययाय हि अनुग्रहस्तन्निवृत्ते प्रात्मलाभाय चेष्यते। अक्षौहिणीनां पतिभिः रसुरैर्नृपलाञ्छनैः भुव आक्रम्यमाणाय अभाराय कृतोद्यमः। कर्माण्यपरिमेयाणि मनसापि सुरेश्वरैः सह सङ्कर्षणश्चक्रे भगवान् मधुसूदनः। कलौ जनिष्यमाणानां दुःखशोकितमोनुदम् अनुग्रहाय भक्तानां सुपुण्यं व्यतनोद्यशः। यस्मिन् सत्कर्णपीयूषे यशस्तीर्थपरे सकृत् श्रोत्राञ्जलिरुपस्पृश्य धुनते कर्मवासिनां भोजवृष्ट्यन्धकमधु शूरसेन दशार्हकैः श्लाघ्ये हितः शश्वत् कुरुसञ्जये पाण्डुभिः। स्निग्धस्मितेक्षितोदारैर्वाक्यैर्विक्रमलीलया प्रलोकं रमयामास मूर्त्या सर्वाङ्गरम्यया। यस्याननं मकरकुण्डलचारुकर्ण व्राजत्कपोलसुभगं सविलासहासं नित्योत्सवं न तत्र पूर्द्रसभिः पिबन्त्यो नार्यो नराश्च मुदिताः कुपिता निमेश्च। जातो गतः पितृगृहात् व्रजमेधितार्थो हत्वा रिपून्सुतशतानि कृतोरुदारः उत्पाद्यते सुपुरुषः क्रतुभिः समीजे। आत्मानमात्मनिगमं प्रथयञ्जनेषु पृथ्व्याः सवै गुरुवरं क्षपयन् कुरूढा मन्तः समुत्थकलिना युधिभूपचम्बः। दृष्ट्या विधूय विजये जयमुद्विघोष्य प्रोच्योद्धवाय च परं समगात् स्वधाम। जय जय श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां नवमस्कन्धे श्रीसूर्यसोमवंशानुकीर्तने यदुवंशानुकीर्तनं नाम चतुर्विंशोऽध्यायः। श्रीकृष्णार्पणमस्तु। पूर्णमिदं नवमः स्कन्धः। हरिः ओं तत्सत्।